तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धं मयैवेति निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन्। अर्जुनं प्रति ऋषिकेशोक्तिपूर्वकं श्रीमद्भगवद्गीता जयन्तीं स्मारयन्ती समागता साप्ताहिकी संस्कृत प्रसार कर्म प्रख्यापन परा इयं वार्तावली। नारायणदत्तः नमामि सर्वान्। अहमस्मि सत्यप्रिया, ममाप्यभिवादनम्। नारायणदत्त गीता जयन्तीम् उपलक्ष्य स्मरामि गीता प्रशस्ति परं श्लोकमिमं। सर्वोपनिषदो गावो दोग्धा गोपालनन्दनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। अवश्यं गीतावचनं तु अमृतरूपं, तर्हि किमर्थं विलम्बः? शृण्वस्तावत् परामर्शप्रदं सुधासमं सुभाषितरूप गीतावचनम् इदम्। नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्धेद कर्मणः। तू स्वभावतः प्राप्त नियत स्वरूप कर्तव्य कर्म कर, क्योंकि कर्म न करने की अपेक्षा कर्म करना श्रेष्ठ है, तथा कर्म न करने से तेरा शरीर निर्वाह भी सिद्ध नहीं होगा। You must perform your action which has been enjoined, because action is superior to inaction, and even the maintenance of your body could not be properly accomplished through inaction. अहो ईदृशैरेव वचनैः समुपेता गीता संसारे सुप्रसिद्धा। उक्तमपि गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः। इत्येतादृशवचनैस्तु शास्त्रविस्तरोऽपि लोकविस्ताराधीनः इति। आम्, लोकोऽपि बलीयान् एव। तर्हि दर्शकाः, लोकं तद्गतं च साप्ताहिकं प्रधानवृत्तं जानीमः प्रवाहि वार्ता माध्यमेन। विमुद्रीकरणं समर्थयन्तः देशवासिनः प्रधानमन्त्रिणा प्रशंसिताः। तेन न्यगादि यदमुना शासनिकनिर्णयेन देशस्य अर्थव्यवस्थायै आधारभूताः कृषकाः व्यवसायिनः कर्मकराश्च लाभमवाप्स्यन्ति। जनैः काठिन्यमनुभूयते, परमायत्याम् असौ निर्णयः सर्वहितकारी सेत्स्यति। न्यूनमुद्रा व्यवहारयुताम् अर्थव्यवस्थां दृढयितुं प्रशासनेन नाना उपायाः घोषिताः। एतदन्तर्गतं डिजिटल माध्यमेन रेलचिटिका पञ्जीकरणे 10 लक्षरूप्यकाणाम् आगोपसुरक्षा, डीजल शिलातैल क्रयणे 0.7% मिता मूल्यापचितिः, सार्वजनिक सामान्य आगोपयोजनार्थं 0.10%, जीवनागोपयोजनार्थं च 0.8% मूल्यापचयः इत्येतानि सौविध्यानि समाहितानि। तमिलनाडु मुख्यमन्त्री जयललिता पञ्चत्वं गता। राष्ट्रपति प्रधानमन्त्री समेतैः नैकैः वरिष्ठनेतृभिः जयललितायै श्रद्धाञ्जलयः समर्पिताः। तमिलनाडु प्रशासनेन तस्याः निधनमालक्ष्य 7 दिवसात्मकः राजकीय शोकः उद्घुष्टः। ओ पन्नीरसेल्वम तमिलनाडु राज्ये नूतन मुख्यमन्त्रित्वेन प्रतिश्रावितः। वरिष्ठाग्रणी न्यायाधीशः जगदीश सिंह खेहड़ा सर्वोच्च न्यायालये अभिनवः प्रधान न्यायाधीशो भविष्यति। स हि प्रधान न्यायाधीशस्य तीरथ सिंह ठाकुरस्य स्थाने पदभारमेनं निर्वक्ष्यति। भारतस्य रिसोर्ससैट द्वितीय ए इत्येषः दूरसंवेद्योपग्रहः सफलतया कक्षायां संस्थापितः। भारतीय अन्तरिक्षानुसन्धान संघटनस्य अध्यक्षः ए.एस. किरणकुमारः समसूचयत् यत् अत्याधुनिकयन्त्रैः संकलित प्रक्षेपणचित्राणाम् अवलोकनम् उत्साहकमासीत्। इलाहाबादोच्च न्यायालयेन त्रिवारं तलाकोच्चारण प्रथा असंविधानिकी घोषिता। न्यायालयेन प्रतिपादितं यत् तलाक प्रथेयं मुस्लिम महिलानाम् अधिकारनाशिनी अस्ति। पाकिस्तानान्ताराष्ट्रिय एयरलाइन्स इत्यस्य विमानमेकं दुर्घटनाग्रस्तम्। यानमारूढाः 48 यात्रिणः मृत्युमुपगताः। इंडोनेशिया देशे असेह प्रान्ते समुद्रगभीरासु दुरापन्न भूकम्पेन शताधिकजनाः कालग्रासीभूताः। अस्यां प्राकृतापदि उद्भस्तेषु क्षतिङ्गतेषु च भवनेषु जीवितजनानाम् अन्वेषणार्थं व्यापकं सुरक्षाभियानं प्रवर्तितम्। जर्मनीस्थे बुजर्बर्ग विश्वविद्यालये अचिरमेव समायोजितायां कार्यगोष्ठ्यां प्रोफेसर गिरीशनाथ झा महोदयेन भारतीय भाषाविज्ञानमाधृत्य सविस्तरम् एका व्याख्यानशृङ्खला प्रस्तुता।
वार्ताप्रवाहं तद्गतप्रभावं च दर्शं दर्शं कुरुक्षेत्रीयं तं संवादप्रवाहं तदीयलोकप्रभावं च अकस्मात् स्मराम्यहम्। संवादप्रवाहं लोकप्रभावं नारायणदत्त कुत्र लग्ना भवदीया मतिः? यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः नूनं च तत् कुरुक्षेत्रं गीतोपदेशगुञ्जितम्। एवं कर्मक्षेत्रलीनाः भारतीयाः वयं गीताजयन्तीं कथं शक्नुमः विस्मर्तुम्? दर्शकाः तर्हि परिपश्यन्तु कुरुक्षेत्रीयगीताजयन्त्याः समुल्लासप्रसारं वृत्तेऽस्मिन्। भगवद गीता या ही समस्त विश्वाय मार्ग प्रदर्शिका श्री कृष्ण संदेश महत्वं पुनः स्थापयितुं प्रसारयितुं च कृत संकल्पेन हरियाणा प्रशासनेन कुरुक्षेत्रे समायोजितः अंतर्राष्ट्रीय गीता महोत्सवः। बहुत ही अच्छा विलक्षण कार्यक्रम हुआ है जिसमें 18,473 छात्र छात्राओं ने मिलकर सांघिक रूप से जो 18 अध्याय के 18 उसमें से एक एक श्लोक यानी कुल 18 श्लोक का जो सामूहिक सांघिक तौर पर मंत्रोच्चार किया है। ये अपने आप में एक विश्व का एक रिकॉर्ड बना है कि इतनी बड़ी संख्या में किसी एक मंत्र का उच्चार एक ही साथ एक दिन किया है। अवसरेस्मिन् विविध विचार गोष्ठ्यः मेलनं सांस्कृतिक कार्यक्रमाः प्रदर्शिन्यः च समायोजिताः। परमस्य महोत्सवस्य मुकुटमणिरासीत् 73,418 छात्राणां समवेतस्वरैः गुञ्जितम् 18 श्लोकी गीतायाः पारायणम्। एतेन पारायणेन किल गीताप्रतिष्ठाभिवर्धन पुरस्सरं गिनीज विश्वकीर्तिमानमपि स्थापितम्। हमें 18,000 विद्यार्थियों के साथ पढ़कर बहुत अच्छा लगा, बल्कि ये बुजुर्गों की हमें हमारे भी पढ़ने की ज़रूरत है क्योंकि हमें इससे बहुत अच्छी बातें सीखने को मिलती हैं। हम अब डेली घर पे अपने एक एक श्लोक पढ़ा करेंगे। समारोहान्तर्गतञ्च अन्ताराष्ट्रिया संगोष्ठी कुरुक्षेत्र विश्वविद्यालये उपकल्पितासीत्, यस्याः मुख्यलक्ष्यं गीता सन्देशस्य पुनः प्रतिष्ठावर्धनम्। गोष्ठ्यां पाश्चात्य विद्वद्भिः अपि सोत्साहं भागो गृहीतः। श्रीमद्भगवद्गीता जीवनस्य आधारमेव, जीवनस्य मार्गः गन्तव्यं च। श्रीमद्भगवद्गीता राष्ट्रीयो ग्रन्थः इति मान्यता अवश्यमेव भवेत्। तदर्थम् एषा सभा सामूहिकरूपेण प्रस्तावं पारितवती यद् राष्ट्रीयग्रन्थत्वेन श्रीमद्भगवद्गीतायाः अवश्यमेव तथैव मानः सम्पूर्णविश्वे भवेत्। The message of Bhagavad Gita is essentially based on universal spiritual principles, which means they can be applied by anyone from any background, at any time in history, and at any place in the universe. कार्यक्रमस्य रमणीयताभिवर्धकेषु सांस्कृतिककार्यक्रमेषु प्रमुखः आसीत् इंडोनेशिया कलाकारैः प्रस्तुता महाभारताधृता नृत्यप्रस्तुतिः। एनामवलोक्य जनाः अतितरां प्रासीदन्। हरियाणा राज्यस्य कुरुक्षेत्र नगरं यत्र भगवता कृष्णेन गीताज्ञानं प्रदत्तमासीत्। अत्र हि गीता जयन्ती अवसरे अन्ताराष्ट्रीय गीता महोत्सवः समायोज्यते, यस्मिन् नैके कार्यक्रमाः अभूवन्। कार्यक्रमेषु आबालवृद्धाः भागं गृहीतवन्तः। छायाङ्कनकारेण राकेशेन सह अहं गवीशद्विवेदी, वार्तावलीवृत्तं डीडी न्यूज़। शोभनं स्मराम्यहं श्रीकृष्णार्जुनसंवादं मञ्चनकौशलम्। मञ्चनकौशलं तत्तु दिल्ली संस्कृताकादम्या आयोजिते 16 संस्काराः इत्याख्ये नाटकमञ्चनेपि दृष्टिपथम् आयातम्।
सद्यः प्रागेव नवदिल्लीस्थे प्यारेलाल भवनस्य सभागारे दिल्ली संस्कृत अकादम्या षोडश संस्कारम् आश्रित्य संस्कृतिः संस्कृताश्रिता इत्याख्यं नाटकं प्रदर्शितम्। आधुनिकसमाजे संस्कृतस्य विकासाय तस्य व्यावहारिकं स्वरूपं च प्रस्तोतुम् अकादम्या नाट्यमञ्चन समारोहोऽयं समायोजितः। नाट्यमञ्चन प्रस्तुतिरियं श्रीनाट्यसंस्थया अभिमञ्चिता। अस्यां संगीतमय्यां सरलायां नाट्यमञ्चन प्रस्तुतौ गर्भाधानाद् आरभ्य अन्त्येष्टिपर्यन्तं समेऽपि 16 संस्काराः सुष्ठुरीत्या संस्कृतसंवादशैल्या प्रदर्शिताः। साम्प्रतं संस्कृतस्य व्यवहारे आनयनम् अपेक्षितमस्ति। तद् नाटकेन वयं दृष्टवन्तः। संस्कृतमाध्यमेन एवं नाटक इत्यादि यदि भवेत् चेत् समाजे संस्कृतस्य प्रचार प्रसारः भवति। अस्य नाट्यस्य दृश्यानां संस्कृतसंवादेषु हास परिहासवचो विन्यासद्वारा कुशीलवैः संस्कृतेतरदर्शकाः अपि मन्त्रमुग्धीकृताः। नाट्यस्य एकैकं संवादाः दर्शकानां मनांसि भृशम् अरञ्जयन्। नाट्यमिदं युगानुकूलमञ्चनद्वारा संस्कृतस्य प्रसाराय अतिशय उपयुक्तम् अवर्तत। संस्कृतभाषायाः जनजनेषु सम्प्रापणाय दिल्ली संस्कृत अकादम्या नाट्यसमारोहः समायोजितः। अनेन नाट्यमञ्चनेन आगामि समये जनजनेषु संस्कृतस्य सम्प्राप्तिः व्याप्तिः वा भविष्यति इति आशास्यते। छायाङ्कनकारेण आर्वी सिंहेन साकम् अहं युवराज भट्टराई, डीडी न्यूज़। श्रीमद्भगवद्गीतायाः सन्देशानां प्रभावः सार्वत्रिकः। मन्ये सरलसंस्कृतशिक्षणक्रमस्यापि तथैव प्रभावः संस्कृतशिक्षणसन्दर्भे। नमस्कारः। वार्तावल्याः संस्कृतशिक्षणक्रमे भवतीनां च हार्दं स्वागतं। पूर्वकक्षायां वयं क्रियाणां प्रयोगं पठितवन्तः। अद्य आदौ तस्यैव अभ्यासः। वयं वार्तावलीं दृष्टवन्तः, वयं संस्कृतं पठितवन्तः, वयं भवती अत्र आगच्छतु, गच्छतु, उपविशतु। एषा गत्वा उपविशति, एषा गत्वा उपविशति। भवान् अत्र आगच्छतु, वदतु किमपि। अहं वार्तावलीं पश्यामि। एषः आगत्य वदति, एषः आगत्य वदति। गच्छतु, क्रीडतु। अरुणकिशोरः क्रीडित्वा गच्छति, भवान् अत्र आगच्छतु, नयतु। विष्णुः कन्दुकं नीत्वा गच्छति, विष्णुः कन्दुकं नीत्वा गच्छति, आगच्छतु। विष्णुः मम कन्दुकम् आनीय आगच्छति, बहु शुभं, गच्छतु। अहं पुस्तकं दत्त्वा तिष्ठामि, अहं पुस्तकं दत्त्वा आगच्छतु। एषः मम पुस्तकम् आदाय आगच्छति, बहु शुभं, गच्छतु। अहम् अधुना श्लोकं पठामि। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः। अहं स्मृत्वा श्लोकं पठामि, अहं स्मृत्वा श्लोकं पठामि। भवती अत्र आगच्छतु, नमस्कारः। एषा दिव्या प्रणम्य वदति, प्रणम्य, एषा दिव्या प्रणम्य वदति। यदा त्वाप्रत्ययः उपसर्गपूर्वकं भवति तदा ल्यप् प्रत्ययः भवति, धातोः ल्यप् प्रत्ययः भवति, त्वा स्थाने ल्यप् भवति। यथा नत्वा प्रपूर्वकं
प्रणम्य गत्वा आपूर्वकम् आगत्य भवान् अत्र आगच्छतु, त्यजतु। एषः कन्दुकं त्यक्त्वा स्वीकरोति, एषः कन्दुकं अहं कन्दुकं परित्यज्य वदामि, अहं कन्दुकं परित्यज्य वदामि। रामः रावणं हत्वा अयोध्याम् आगतवान्, सैनिकः शत्रुं हत्वा स्वदेशम् आगतवान्। एवमेव वर्तमानकाले, भविष्यत्काले अथवा भूतकाले एतेषां प्रयोगः भवति। यथा रामः रावणं हत्वा अयोध्याम् आगतवान्, वयं लेखं लिखित्वा स्मरिष्यामः। भवती अत्र आगच्छतु, श्लोकं गायतु। पाठेयेम संस्कृतं सपदि परम वैभवं, प्रापयेम भारतं सपदि परम वैभवं। प्रीतिः बहु शोभनं। वयं सर्वेपि मिलित्वा संस्कृतं पठामः। वयं सर्वे मिलित्वा संस्कृतं पठामि। मिलित्वा सम्मिल्य संस्कृतं पठामः। सम्मिल्य संस्कृतं पठामि। बहु शोभनं। अधुना एकं गीतम्। एषा पिपीलिका, एषा पिपीलिका, पिपीलिकाम् उपलक्ष्य गत्वा किंचित् दूरं गच्छति, विरमति स्थित्वा किंचित् तिष्ठति, धृत्वा भारं शीघ्रं गच्छति, उपरि च गत्वा नीचे पतति, पिपीलिका पिपीलिका पुनः उत्थाय भारं वहति, परस्परं सहयोगं चरति, संगे भूत्वा श्रमं चरित्वा, कृत्वा कृत्वा सफला भवति, पिपीलिका पिपीलिका। साम्प्रतं सम्पन्ना इयं कक्षा। आगामि सप्ताहे पुनः समागमिष्यामः। तावत्पर्यन्तं नमस्कारः। नमस्कार। वार्तावल्याः व्यासप्रभागीयं सरलसंस्कृतशिक्षणक्रमस्य गीतान्त्यं कस्मै न रोचेत। आम्, सरलं संस्कृतगीतं मधुरञ्च सङ्गीतं मे रोचते तमाम्। संस्कृतगीते रुचिः तर्हि शृणोतु। जीवनम् अन्यत् किमपि नहि तावकं मामकं कथारूपम्। अरे, अनेन तु भवता स्मारितम् अस्मदीय स्पर्धागीतम् एतत्। एक प्यार का नगमा है, एक प्यार का नगमा है, मौजों की रवानी है। स्वरसाम्राज्ञाः लता मंगेशकरस्य मधुरस्वरे प्रेममयगीतस्यास्य संस्कृतानुवादप्रेषकेषु अद्यतनविजेता वर्तते डॉक्टर हरेकृष्ण मेहरः। जीवनं न किञ्चित्
पाषाणं जलं पूर्णं जीवनं न किञ्चिदपरं तव ममैव गाथेयम् एकं प्रणयगीतम्। La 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 वात्याहि समायात्री आगत्य च गन्ते सा स्वल्पायुः कयोऽभ्युदयम् आच्छाद्यलयं गन्ता अवशिष्यते तच्छाया अवशिष्यते तच्चिह्नं जीवनं न किञ्चिदपरं तव ममैवं गाथेयम् एकं प्रणयगीतम्। भूयो भूयः वर्धापनं महोदय स्निग्धानुवाद प्रेषणाय। सम्प्रति च कालः नूतन स्पर्धा गीतोद्घोषणस्य किञ्च तन्नूतनं गीतं स्यात्। सर्वत्र प्रेम्णः वर्धनाय प्रेम प्रख्यापकं गीतमेव अस्मिन् पर्यायेऽपि स्यात्। एवं भवतु तर्हि नूतन स्पर्धा गीतमिदं। दो दिल मिल रहे हैं मगर चुपके चुपके, दो दिल मिल रहे हैं मगर चुपके चुपके, सबको हो रही है, हाँ सबको हो रही है खबर, चुपके चुपके हो। गीतस्यास्य गेयतानुकूलमौलिकानुवादप्रेषणाय अन्तिमोऽवधि वर्तते डिसेम्बर मासस्य 29 दिनाङ्कः। तदनु अस्य मासस्य 24 दिनाङ्के स्पर्धाविजेतुर्घोषणं च विधास्यते। तर्हि शीघ्रं प्रेषयन्तु एतद् गीतानुवादं सहृदयाः भवन्तः। सम्प्रति च कालः भवदीयपत्रोल्लेखस्य। नवदिल्लीतः डॉक्टर प्रेमसिंह सिकरवारः वार्तावलीं प्रशंसन् लिखति यत् अयं वार्तावली कार्यक्रमः सर्वेषां कृते ज्ञानवर्धकः उपयोगी च वर्तते। अनेन कार्यक्रमेण भाषायाः विकासो भवति, पुष्टा च भूत्वा इयं जनभाषारूपेण समृद्धा भविष्यति। वार्तावलीं विलोक्य हृष्टमनाः डॉक्टर सतीश कपूरः जम्मूकश्मीरतः सूचयति यत् सुचारुतया व्यवस्थितः सुघटितश्च सोऽयं वार्तावली कार्यक्रमो दूरदर्शनस्य सुतरां प्रशंस्यः प्रयासः, यः खलु सुदूरदर्शनत्वे सत्यपि न केवलं संस्कृतज्ञमानसनिधिम् अधिकरोति, प्रत्युत अनुदिनं जनहृदय समीपताम् आतनोति। उत्साहवर्धकाः दर्शकाः वार्तावल्याः सौष्ठवं तु भवद्दर्शकपत्राधीनमेव इति सम्भावयामो वयम्। प्रिय दर्शकाः, वार्तावल्याः अर्धहोरावधिकः सौष्ठवप्रसारणकालस्तावत् सम्प्रति सम्पूर्णतो याते सम्पन्नताम्। तर्हि अनुज्ञापयन्तु अस्मान् पुनर्मेलनाय। नमो नमः।